स्वाक्षामध्येवो अधिदुरिताग्निः प्रत्नोषि कमीड्यो अध्वरेषु सनाश्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनवं विप्रय स्वास्मभ्यं च सौभगमायजस्व नमः जयं भगवता सर्वे
है कुमार विमहे नमस्तस्ये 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 नमो नमः। या देवी सर्वभूतेषु ताया रूपेण संस्थिता।
नमस्तस्यै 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 नमो नमः यादेवि सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः यादेवि सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमो नमः क्षितिरूपेण या कृष्णमेतद्व्याप्यस्तुता जगत् नमस्तस्यै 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 नमो नमः त्रिगुणात्मक स्वरूपिणी चंडिका देव्यै नमः नानाविध परिमल पत्रपुष्पाणि कुंकुमार्चनं समर्पयामि भूर्भुवस्सुवः भूहि फलसभायुक्तं नागवल्लीतलेऽर्पितं कल्पूरचूर्ण संयुक्तं ताम्बूलं प्रतिगृह्यताम् त्रिगुणात्मक स्वरूपिणी चंडिका देव्यै नमः नालिकेर कंठद्वयं कदली फलताम्बूलं निवेद्य निवेदनानन्तरमाचमनीयं समर्पयामि योपां पुष्पं वेद पुष्पवान् प्रजावाहं सुधान् भवति चन्द्रमावापां पुष्पं पुष्पवान् प्रजावाहं सुधान् भवति य एवं वेद योपायतनं वेद आयतनवान् भवति स्वरूप चंडिका देवी नमः वेदोक्त मंत्र पुष्पांजलिं समर्पयामि ओम जादवे दशे सुनवामसोपमरादि यतोनिदः दिवेदः सनपरिषदति दुर्गाणि विश्वाधावे वसन्तन्दुरितादग्निः तानग्निवर्णान् तपसा ज्वलन्ति वैरोचने कर्मफले चतुष्टाः दुर्गा देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयाणव्य अस्मा स्वस्तिभिरति दुर्गाणि विश्वाहा पूश्च पृद्वीपदूराण गुर्वे भवा दोदायतनयाय संयोः विश्वाणिना दुर्ग्रह जातवे धस्यन्दुर्नलाभादुरितादिपरुषे अग्ने त्रिवन्मनसा गृढानाः स्मारम्भोद्यभितादनूनाः पृथडादिरंसमानमुग्रमग्निगम्भुवे परमारतस्ताः ते सनपर्षदति दुर्गाणि विश्वाक्षामद्येव अनिर्वृताग्निः ऋचां प्राचीप खदीति गुच्छते ऋग्वेदप्रिये ऋग्वेदमवधारज ॐ अग्निवेहेण पुरोहितं यज्ञस्य देव मृद्विजम् होताहारं रत्नदारम् दक्षिणामा गुर्यजुषामपारां यजुर्वेदप्रिये याजुषमवधारज ॐ सिद्धोर्जयत्वा भाजवस्तो भाजवस्तु देवावत्सविता प्रार्पयतु श्रेष्ठतमाजगर्भणे साम्ना बुधि चेप खबेदु गुच्छदे सामवेदप्रिये सामवेदमवधारज ॐ अग्नायायि वेदजे गृधानो हव्यदादजे अथर्वनाभङ्गिरसां प्रदीचेः अथर्वणवेदप्रिये अथर्वणवेदमवधारज सन्ना देवीरविट्टयापवन्तुलीलये मङ्गलानि सन्तु अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु सर्वं श्रीदुर्गाम्बिका दिव्यचरणारविन्दार्पणमस्तु ॐ गौरीविभागसलिला निदच्छद्येतपदे त्रिपदे सा चतुष्पदे अष्टापदा भूमि